हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनम्। ॐ महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीसद्गुरुचरणारविन्दाभ्यां नमः। ओम रुद्रप्रश्न लघुन्यासम्। अधात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्गं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटा शिखामुद्योतधारिणं वृषस्कन्दसमारूढम् उमादेहार्थधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। अधातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः। आदितयेव तीर्थे स्नात्वा उदेत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यो तिष्ठेताम्, कर्णयोरश्विनौ तिष्ठेताम्, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्न्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवाशङ्करौ तिष्ठेताम्, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतिष्ठन्तु, सर्वेष्वङ्गेषु सर्वदेवता यथास्थानं तिष्ठन्तु, मां रक्षन्तु। अग्निर्मे वाचि श्रितः वाग्हृदये, हृदयं मयि अहममृते, अमृतं ब्रह्मणि। वायुर्मे प्राणे श्रितः, प्राणो हृदये, हृदयं मयि अहममृते, अमृतं ब्रह्मणि। सूर्यो मे चक्षुषि श्रितः, चक्षुर्हृदये, हृदयं मयि अहममृते, अमृतं ब्रह्मणि। चन्द्रमा मे मनसि श्रितः, मनो हृदये, हृदयं मयि अहममृते, अमृतं ब्रह्मणि। दिशो मे श्रोत्रे श्रिताः, श्रोत्रगुं हृदये, हृदयं मयि अहममृते, अमृतं ब्रह्मणि। आपो मे रेतसि श्रिताः, रेतो हृदये, हृदयं मयि अहममृते, अमृतं ब्रह्मणि।
पृथिवी मे शरीरे श्रिताः शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः